श्रीव्यासकृतं पितृस्तोत्रं जाबालिरुवाच गुरून् वद महाभाग वेदव्यासजगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पिन्तुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्युक्तवीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयं शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपदमोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मं दात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादशमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होमं जपादेयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सद्ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। श्रीशनैश्चरस्तोत्रम् ॐ अस्य श्रीशनैश्चरस्तोत्रमहामन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं नं शक्तिः मं कीलकं शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः करन्यासः शनैश्चराय अंगुष्ठाभ्यां नमः
मंदगतये तर्जनीभ्यां नमः। अधोक्षजाय मध्यमाभ्यां नमः। सौराय अनामिकाभ्यां नमः। शुष्कोदराय कनिष्ठिकाभ्यां नमः। छायात्मजाय करतलपृष्ठाभ्यां नमः। अंगन्यासः शनैश्चराय हृदयाय नमः। मंदगतये शिरसे स्वाहा। अधोक्षजाय शिखायै वखट। सौराय कवचाय हुं। शुष्कोदराय नेत्रत्रयाय वषट। छायात्मजाय अस्त्राय फट। ध्यानम् चापासनो गृधरथस्तु नीलः। प्रत्यङ्मुखः काश्यपगोत्रजातः। सशोलचापेषु गदाधरो व्यात्। सौराष्ट्रदेशप्रभवश्च सौरिः। नीलाम्बरो नीलवपुः किरीटी। गृध्रासनस्थो विकृताननश्च। केयोरहारा दिविभूषिताङ्गः। सदास्तु मे मन्दगतिः प्रसन्नः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः। सर्वात्मने तुभ्यं नमो नीलाम्बराय च। द्वादशाष्टमजन्मानि द्वितीयान्तेषु राशिषु ये ये मे सङ्गता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं। पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः। रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तदीपाधिपो बली। कृत्तिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः। रोहिणी सकटं भीत्वा शनिर्यास्यति साम्प्रतम्। इत्थं शकटभेदेन सुरासुरभयङ्करम्। द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणम्। देशाश्च नगरग्रामाः भयभीताः समन्ततः। ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम्। एवमुक्तस्तवो वाक्यं मन्त्रिभिः सह पार्थिवः। व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं। पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन्। समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः। प्रजानां परिरक्षायै सर्वज्ञाः सर्वदर्शिनः। तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत्। शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः। अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा। स तु सञ्चित्य मनसा सहसा पुरुषर्षभः। समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं। रथमारुह्य वेगेन गतो नक्षत्रमण्डलं। सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं। रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा। रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते। हंसवर्णहयैर्युक्ते महाकेतुसमुच्छिते। दीप्यमानो महारक्ता किरीटकटकादिभिः। बभ्राज सतदाकाशे द्वितीय इव भास्करः। अकारणपूर्णचापेन संहारास्त्रं न्ययोजयत्। संहारास्त्रं सनिर्दृष्ट्वा सुरासुरभयङ्करं। कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं। दृष्ट्वा दशरथं चाग्रे तस्थौ सौभ्रुकुटीमुखः। हसित्वा तद्भयात् सौरी हृदं वचनमब्रवीत्।
पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं। दशरथ उवाच प्रसादं कुरु मे सौरे वरदो यदि मे स्थितः अद्य पभृति मे राष्ट्रे पीडा कार्या न कस्यचित् रोहिणीं भेदयित्वा तु न गन्तव्यं त्वया शनि सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनी द्वादशाब्दं तु दुर्भिक्ष्यं न कदाचिद् भविष्यति याचितं तु मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतं कितिरेषा त्वदीया च त्रैलोक्ये संभविष्यति प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु संप्राप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुस्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकम् राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालनष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मंदगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुस्सहदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तिह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागरः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबल एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः शनिरुवाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुव्रत वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितां। दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां। शनिरुवाच ग्रहणाच्च ग्रहाज्ञेयाः ग्रहाः पीडाकरः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षिमृगावृक्षाः
पीडां मुच्यन्तु सर्वदा। त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडां मुञ्चामि तस्य वै। मृत्युस्थाने गतो वापि जन्मव्ययगतोऽपि वा पठति श्रद्धया युक्तः शुचिः स्नात्वा समाहितः। शमीपत्रैः समव्यर्च्य प्रतिमां लोहजां मम मशोदनं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां। कृष्णाङ्गां महिषीं वस्त्रं मामुद्दिश्य द्विजायते। मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत्। पूजयित्वा जपे स्तोत्रं भुक्त्वा चैव कृताञ्जलिः। तस्य पीडां न चैवाहं करिष्यामि कदाचन। गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च रक्ष्यामि सततं तस्य पीडास्वन्यग्रहस्य च। अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत्। सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगमत् नृपः। स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा। कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः। मार्ताण्डजस्तथा सौरिः पातङ्गिर्ग्रहनायकः। ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः। 12 नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते। मन्दवारे शुचिः स्नात्वा मिताहारो जितेन्द्रियः। तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः। पूरयित्वान्नपानाद्यैः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं। राज्यकामो लभेत् राज्यं जयार्थी विजयी भवेत्। आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात्। यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः। चिन्तितानि च सर्वाणि ददाति च न संशयः। जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो। गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेषां पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धशित्युक्तवीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यतनात्तु पितरं यस्तु
कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपदमोद्भवो येन तुष्टाव पितरं सतं। ब्रह्मोवाच ॐ नमः पित्रे जन्म दात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादशमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादेयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सद्ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। श्रीशनैश्चरस्तोत्रम्। ॐ अस्य श्रीशनैश्चरस्तोत्रमहामन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं नं शक्तिः मं कीलकं शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः शनैश्चराय अंगुष्ठाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोक्षजाय मध्यमाभ्यां नमः सौराय अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः छायात्मजाय करतलपृष्ठाभ्यां नमः। अंगन्यासः शनैश्चराय हृदयाय नमः मंदगतये शिरसे स्वाहा अधोक्षजाय शिखायै वखट सौराय कवचाय हुं शुष्कोदराय नेत्रत्रयाय वषट छायात्मजाय अस्त्राय फट। ध्यानम् चापासनो गृधरथस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः सशोलचापेषु गदाधरो व्यात् सौराष्ट्रदेश प्रभवश्च सौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयोरहारा दिविभूषितांगः सदास्तु मे मंदगतिः प्रसन्नः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं नमो नीलाम्बराय च। द्वादशाष्टम जन्मानि द्वितीयान्तेषु राशिषु ये ये मे संगता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं
पुरा कैलासशिखरे पार्वत्ये शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः। रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तदीपाधिपो बली। कृत्तिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः रोहिणी सकटं भीत्वा शनिर्यास्यति साम्प्रतम्। इत्थं शकटभेदेन सुरासुरभयङ्करम् 12 तु दुर्भिक्ष्यं भविष्यति सुदारुणम्। देशाश्च नगरग्रामाः भयभीताः समन्ततः ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम्। एवमुक्तस्तवो वाक्यं मन्त्रिभिः सह पार्थिवः व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन्। समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः। प्रजानां परिरक्षायै सर्वज्ञाः सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत्। शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा। स तु सञ्चित्य मनसा सहसा पुरुषर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं। रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतुसमुच्छिते दीप्यमानो महारक्ता किरीटकटकादिभिः बभ्राज सतदाकाशे द्वितीय इव भास्करः। अकारणपूर्णचापेन संहारास्त्रं न्ययोजयत्। संहारास्त्रं सनिर्दृष्ट्वा सुरासुरभयङ्करं कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं। दृष्ट्वा दशरथं चाग्रे तस्थौ सभ्रुकुटीमुखः हसित्वा तद्भयात् सौरी हृदं वचनमब्रवीत्। पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः। वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं। दशरथ उवाच प्रसादं कुरु मे सौरे वरदो यदि मे स्थितः। अद्य पभृति मे राष्ट्रे पीडा कार्या न कस्यचित्। रोहिणीं भेदयित्वा तु न गन्तव्यं त्वया शने। सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनी। 12 तु दुर्भिक्ष्यं न कदाचिद् भविष्यति। याचितं तु मया सौरे नान्यमिच्छाम्यहं वरम्। एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतं। कितिरेषा त्वदीया च त्रैलोक्ये संभविष्यति। प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा। एवं वरं तु संप्राप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुस्थाप्य भूत्वा चैव कृताञ्जलिः। ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकम्। राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च। नमो नीलमुखाब्जाय नीलोत्पलनिभाय च। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयानक। नमः पुरुषनेत्राय
स्थूलरोणे नमो नमः। नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः। नमो दीर्घाय शुष्काय कालनष्टाय ते नमः। नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः। नमो घोराय रौद्राय भीषणाय करालिने। नमस्ते सर्वभक्षाय वलीमुख नमोस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने। अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः। नमो मंदगते तुभ्यं निस्त्रिंशाय नमो नमः। नमो दुस्सहदेहाय नित्ययोगरताय च। ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते। ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तिह तव दृष्ट्यावलोकिताः। देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागरः सर्वे नाशं यान्ति समूलतः। प्रसादं कुरु मे सौरे वरदोऽसि महाबल। एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः। अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः। शनिरुवाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुव्रत। वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितां। दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित्। देवासुरमनुष्याणां पशुपन्नगपक्षिणां। शनिरुवाच ग्रहणाच्च ग्रहाज्ञेयाः ग्रहाः पीडाकरः स्मृताः। अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षिमृगा वृक्षाः पीडां मुच्यन्तु सर्वदा। त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः। एककालं क्वचित् कालं पीडां मुञ्चामि तस्य वै। मृत्युस्थाने गतो वापि जन्मव्ययगतोऽपि वा पठति श्रद्धया युक्तः शुचिः स्नात्वा समाहितः। शमीपत्रैः समव्यर्च्य प्रतिमां लोहजां मम। मशोदनं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां। कृष्णाङ्गां महिषीं वस्त्रं मामुद्दिश्य द्विजायते। मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत्। पूजयित्वा जपे स्तोत्रं भुक्त्वा चैव कृताञ्जलिः। तस्य पीडां न चैवाहं करिष्यामि कदाचन। गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च रक्ष्यामि सततं तस्य पीडास्वन्यग्रहस्य च। अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत्। सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं। शनिना चाभ्यनुज्ञातः स्वस्थानमगमत् नृपः। स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा। कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः। मार्ताण्डजस्तथा सौरिः पातङ्गिर्ग्रहनायकः। ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः।
द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते। मन्दवारे शुचिः स्नात्वा मिताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपानाद्यैः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेत् राज्यं जयार्थी विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः। जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पिन्तुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्युक्तवीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयं शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपदमोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मं दात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादशमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होमं जपादेयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं
नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सद्ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। श्री शनैश्चर स्तोत्रम्। ओम अस्य श्री शनैश्चर स्तोत्र महामन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता शं बीजं नं शक्तिः मं कीलकं शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। शनैश्चराय अंगुष्ठाभ्यां नमः। मंदगतये तर्जनीभ्यां नमः। अधोक्षजाय मध्यमाभ्यां नमः। सौराय अनामिकाभ्यां नमः। शुष्कोदराय कनिष्ठिकाभ्यां नमः। छायात्मजाय करतलपृष्ठाभ्यां नमः। अंगन्यासः। शनैश्चराय हृदयाय नमः। मंदगतये शिरसे स्वाहा। अधोक्षजाय शिखायै वखट। सौराय कवचाय हुं। शुष्कोदराय नेत्रत्रयाय वषट। छायात्मजाय अस्त्राय फट। ध्यानम्। चापासनो गृधरथस्तु नीलः। प्रत्यङ्मुखः काश्यपगोत्रजातः। सशोलचापेषु गदाधरो व्यात्। सौराष्ट्रदेश प्रभवश्च सौरिः। नीलाम्बरो नीलवपुः किरीटी। गृध्रासनस्थो विकृताननश्च। केयोरहारा दिविभूषितांगः। सदास्तु मे मंदगतिः प्रसन्नः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं। नमो नीलाम्बराय च। द्वादशाष्टम जन्मानि द्वितीयान्तेषु राशिषु ये ये मे संगता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं। पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः। रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तदीपाधिपो बली। कृत्तिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः। रोहिणी सकटं भीत्वा शनिर्यास्यति साम्प्रतम्। इत्थं शकटभेदेन सुरासुरभयङ्करम्। द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणम्। देशाश्च नगरग्रामाः भयभीताः समन्ततः। ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम्। एवमुक्तस्तवो वाक्यं मन्त्रिभिः सह पार्थिवः। व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं। पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन्। समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः। प्रजानां परिरक्षायै सर्वज्ञाः सर्वदर्शिनः। तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत्। शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः। अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा। स तु सञ्चित्य मनसा सहसा पुरुषर्षभः। समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं। रथमारुह्य वेगेन गतो नक्षत्रमण्डलं। सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं। रोहिणीं पृष्ठतः स्थाप्य
राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतुसमुच्छिते दीप्यमानो महारक्ता किरीटकटकादिभिः बभ्राज सतदाकाशे द्वितीय इव भास्करः अकारणपूर्णचापेन संहारास्त्रं न्ययोजयत् संहारास्त्रं सनिर्दृष्ट्वा सुरासुरभयङ्करं कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं दृष्ट्वा दशरथं चाग्रे तस्थौ सभ्रुकुटीमुखः हसित्वा तद्भयात् सौरी हृदं वचनमब्रवीत् पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं। दशरथ उवाच प्रसादं कुरु मे सौरे वरदो यदि मे स्थितः अद्य पभृति मे राष्ट्रे पीडा कार्या न कस्यचित् रोहिणीं भेदयित्वा तु न गन्तव्यं त्वया शने सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनी द्वादशाब्दं तु दुर्भिक्ष्यं न कदाचिद् भविष्यति याचितं तु मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतं कितिरेषा त्वदीया च त्रैलोक्ये संभविष्यति प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु संप्राप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुस्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकम् राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालनष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मंदगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुस्सहदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तिह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागरः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबल एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः शनिरुवाच
तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुव्रत वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितां। दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां। शनिरुवाच ग्रहणाच्च ग्रहाज्ञेयाः ग्रहाः पीडाकरः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षिमृगा वृक्षाः पीडां मुच्यन्तु सर्वदा। त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडां मुञ्चामि तस्य वै। मृत्युस्थाने गतो वापि जन्मव्ययगतोऽपि वा पठति श्रद्धया युक्तः शुचिः स्नात्वा समाहितः। शमीपत्रैः समव्यर्च्य प्रतिमां लोहजां मम मशोदनं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां। कृष्णाङ्गां महिषीं वस्त्रं मामुद्दिश्य द्विजायते मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत्। पूजयित्वा जपे स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन। गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च रक्ष्यामि सततं तस्य पीडास्वन्यग्रहस्य च। अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत्। सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगमत् नृपः। स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा। कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्ताण्डजस्तथा सौरिः पातङ्गिर्ग्रहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः। 12 नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते। मन्दवारे शुचिः स्नात्वा मिताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः। पूरयित्वान्नपानाद्यैः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं। राज्यकामो लभेत् राज्यं जयार्थी विजयी भवेत्। आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात्। यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः।